गुरुभ्यो नमः। श्री दत्तात्रेय अष्टोत्तर शतनामावली। जटाधरं पाण्डुरङ्गं शूलहस्तं कृपानिधिं सर्वरोगहरं देवं दत्तात्रेयमहं भजे। ओम श्री दत्ताय नमः। ओम देवदत्ताय नमः। ओम ब्रह्मदत्ताय नमः। ओम विष्णुदत्ताय नमः। ओम शिवदत्ताय नमः। ओम अत्रिदत्ताय नमः। ओम आत्रेयाय नमः। ओम अत्रिवरदाय नमः। ओम अनसूयाय नमः। ओम अनसूयसूनवे नमः। ओम अवधूताय नमः। ओम धर्माय नमः। ओम धर्मपरायणाय नमः। ओम धर्मपतये नमः। ओम सिद्धाय नमः। ओम सिद्धिदाय नमः। ओम सिद्धिपतये नमः। ओम सिद्धिसेविताय नमः। ओम गुरवे नमः। ओम गुरुगम्याय नमः। ओम गुरोद्गुरुताय नमः। ओम गरिष्ठाय नमः। ओम वरिष्ठाय नमः। ओम महिष्ठाय नमः। ओम महात्मने नमः। ओम योगाय नमः। ओम योगगम्याय नमः। ओम योगादेशकराय नमः। ओम योगपतये नमः। ओम योगीशाय नमः। ओम योगाधीशाय नमः। ओम योगपरायणाय नमः। ओम योगिध्येयाङ्घ्रिपङ्कजाय नमः। ओम दिगंबराय नमः। ओम दिव्यांबराय नमः। ओम पीतांबराय नमः। ओम श्वेतांबराय नमः। ओम चित्रांबराय नमः। ओम बालाय नमः। ओम बालवीर्याय नमः। ओम कुमाराय नमः। ओम किशोराय नमः। ओम कंदर्पमोहनाय नमः। ओम अर्धांगालिंगितांगनाय नमः। ओम सुरागाय नमः। ओम विरागाय नमः। ओम वीतरागाय नमः। ओम अमृतवर्षिणे नमः। ओम उग्राय नमः। ओम अनुग्ररूपाय नमः। ओम स्थवीराय नमः। ओम स्थवीयसे नमः। ओम शांताय नमः। ओम अघोराय नमः। ओम गुढाय नमः। ओम ऊर्ध्वरेतसे नमः। ओम एकवक्त्राय नमः। ओम अनेकवक्त्राय नमः। ओम द्विनेत्राय नमः। ओम त्रिनेत्राय नमः। ओम द्विभुजाय नमः। ओम षड्भुजाय नमः। ओम अक्षमालिने नमः। ओम कमण्डलधारिणे नमः। ओम शूलिने नमः। ओम धमरुधारिणे नमः। ओम शङ्खिने नमः। ओम गदिने नमः। ओम मुनये नमः। ओम मौनिने नमः। ओम श्रीविरूपाय नमः। ओम सर्वरूपाय नमः। ओम सहस्रशिरसे नमः। ओम सहस्राक्षाय नमः। ओम सहस्रबाहवे नमः। ओम सहस्रायुधाय नमः। ओम सहस्रपादाय नमः। ओम सहस्रपद्मार्चिताय नमः। ओम पद्महस्ताय नमः। ओम पद्मपादाय नमः। ओम पद्मनाभाय नमः। ओम पद्ममालिने नमः। ओम पद्मगर्भारुणाक्षाय नमः। ओम पद्मकिञ्जल्कवर्चसे नमः। ओम ज्ञानिने नमः। ओम ज्ञानगम्याय नमः। ओम ज्ञानविज्ञानमूर्तये नमः। ओम ध्यानिने नमः। ओम ध्याननिष्ठाय नमः। ओम ध्यानसीमितमूर्तये नमः। ओम धूलिधूसरिताङ्गाय नमः। ओम चन्दनलिप्तमूर्तये नमः। ओम भस्मोद्धूलितदेहाय नमः। ओम दिव्यगन्धानुलेपिने नमः। ओम प्रसन्नाय नमः। ओम प्रमत्ताय नमः। ओम प्रकृष्टार्थप्रदाय नमः। ओम अष्टैश्वर्यप्रदाय नमः। ओम वरदाय नमः। ओम वरीयसे नमः। ओम ब्रह्मणे नमः। ओम ब्रह्मरूपाय नमः। ओम विष्णवे नमः। ओम विश्वरूपिणे नमः। ओम शङ्कराय नमः। ओम आत्मने नमः। ओम अन्तरात्मने नमः। ओम परमात्मने नमः। इति श्री दत्तात्रेय अष्टोत्तरशतनामावलिः समाप्तः। हरिः ओम तत्सत्।